ଓଁ ସଂ ଶନିଶ୍ଚରାୟ ନମଃ। ପ୍ରିୟ ବନ୍ଧୁଗଣ, ଆଜି ଆଷାଢ଼ ମାସ ଶୁକ୍ଳପକ୍ଷ ଶନିବାର। ଆଜି ଶନିଦେବଙ୍କର ମନ୍ତ୍ର ଜପ କିମ୍ବା ଶ୍ରବଣ କଲେ ସମସ୍ତ ବାଧାବିଘ୍ନ ଦୂର ହୋଇଥାଏ, ଗ୍ରହାରିଷ୍ଟ ଖଣ୍ଡନ ହୋଇଥାଏ, ଦୁଃଖ ବିପତ୍ତି ଦୂର ହେବା, ଯେକୌଣସି ପରିସ୍ଥିତି ଆସିଲେ ଶନିଦେବ ସେଥିରୁ ରକ୍ଷା କରିବେ। ବନ୍ଧୁଗଣ, ଶନିଦେବଙ୍କର କୃପା ପ୍ରାପ୍ତି ପାଇଁ ଆସନ୍ତୁ ଆଜି ତାଙ୍କର ଏହି ମନ୍ତ୍ରକୁ ଶ୍ରବଣ କରିବା। ସନାତନ ଧର୍ମ ସହିତ ଯୋଡ଼ି ହୋଇ ରହିବା ପାଇଁ ଲିସା ମହାନ୍ତି ମୋଟିଭେସନାଲ ଲାଇଫ୍ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ଭିଡ଼ିଓକୁ ଗୋଟେ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ଏବଂ କମେଣ୍ଟରେ ଜୟ ଶନିଦେବ ନିଶ୍ଚୟ ଲେଖନ୍ତୁ। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ। सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा। ॐ सं शनैश्चराय नमः। ॐ भानुपुत्राय यमाग्रजाय धनाय स्वाहा। ॐ विष्णुभक्ताय नीलञ्जननिभाय मन्दाय स्वाहा।